जगद्दात्री महं देवी मारी राधयिषु शुभां स्तोषे प्रणमशिरसा ब्रह्मयोनिं सरस्वती सदस देवी यत्किंचन मोक्ष वचादवत्पदं तत्सर्वं त्वय्य संयोगं योगवद्देवी संस्थितं तमक्षरं परं देवी यत्र सर्वं प्रतिष्ठितं अक्षरं परमं देवी संस्थितं परमाणुवत् अक्षरं परमं ब्रह्म विश्वं चैतत्क्षरात्मकं दारुण्यवस्थितो वह्निर्भौमाच्च परमाणवः तथा त्वयि स्थितं ब्रह्म जगच्चेदमशेषतः ओङ्काराक्षरसंस्थानं यत्तुदा विस्तिरास्थिरम् तत्र मात्रात्रयं सर्वमस्ति यद्देवि नास्ति च त्रयलोकास्त्रयो वेदास्त्रैविद्यं पावकत्रयम् त्रीणि ज्योतींषिवर्णा च त्रयो धर्मागमास्तथा त्रयो गुणास्त्रयशब्द त्रयो वेदास्तदाश्रमाः त्रयकालस्तदावस्थाः पितरो हर्निषादयः एतन्मातात्रयं देवी तव रूपं सरस्वती विभिन्नदर्शिनामाद्या ब्रह्मणो हि सनातनाः सोम संस्थाः विहि संस्था पाक संस्था च सप्तयाः तास्वदुच्चारणा देवी क्रियन्ते ब्रह्मवादिभिः अनिरिद्देश्यं तथा चान्यदर्धमात्रान्वितं परम् अविकारक्षयदिवम् परिणाम विवर्जितं तवैतत्परमं रूपं यन्न शक्यं मयोदितुं न चास्येन च तज्जिह्वा ताम्रोष्टादिभिरुच्यते इन्द्रोऽपि वसवो ब्रह्मा चन्द्रार्कौ ज्योतिरेव च विश्वावासं विश्वरूपं विश्वेशं परमेश्वरं सांख्या वेदान्तवादोक्तं बहुशाखास्तिरीकृतं अनादिमध्यनिधनं सदसन्न सदेव यत् एकत्वं नेकनाप्येकं भवभेदसमाश्रितम् अनाख्यं षड्गुणाख्यं च वर्गाख्यं त्रिगुणाश्रेयं नानाशक्तिमतामेकं शक्तिवैभविकं परम् सुखासुखं महासौख्यरूपं त्वयि विभाव्यते एवं देवि त्वया व्याप्तं सकलं निष्कलं च यत् अद्वैतावस्थितं ब्रह्म यत्स्वद्वैते व्यवस्थितं येर्धानि चाये विनश्यन्ति चान्ये ये वा स्थूला ये च सूक्ष्मातिसूक्ष्माः ये वा भूमौ ये तन्तरिक्षेऽन्यतो वा तेषां तेषां त्वत्त एवोपलब्धिः यच्चामूर्तं यच्चमूर्तं समस्तं यद्वा भूतेष्वकमेकं च किञ्चित् यद्दिव्यस्तिक्ष्मातलेखेऽन्यतो वा
त्वत्सम्बन्धं त्वत्स्वरैर्वञ्जनैश्च इति श्रीमार्कण्डेयपुराणे त्रयोविंशोऽध्याये अश्वतरप्रोक्तमहासरस्वतीस्तवं सम्पूर्णम्। जगद्दात्री महं देवी मारिराधयिषु शुभां स्तोषे प्रणमशिरसा ब्रह्मयोनिं सरस्वतीं। सदस्वदेवी यत्किञ्चन्मोक्ष वच्चार्दवत्पदं तत्सर्वं त्वय्य संयोगं योगवद्देवि संस्थितम्। तमक्षरं परं देवि यत्र सर्वं प्रतिष्ठितम् अक्षरं परमं देवि संस्थितं परमाणुवत्। अक्षरं परमं ब्रह्म विश्वं चैतत्क्षरात्मकं दारुण्यवस्थितो वह्निर्भौमाच्च परमाणवः। तथा त्वयि स्थितं ब्रह्म जगच्चेदमशेषतः ओङ्काराक्षरसंस्थानं यत्तुदा विस्तिरास्थिरम्। तत्र मात्रात्रयं सर्वमस्ति यद्देवि नास्ति च त्रयलोकास्त्रयो वेदास्त्रैविद्यं पावकत्रयम्। त्रीणि ज्योतींषिवर्णाच्च त्रयो धर्मागमास्तथा त्रयो गुणास्त्रयशब्दस्त्रयो वेदास्तथाश्रमाः। त्रयःकालस्तदावस्थाः पितरो हर्निषादयः एतन्मातात्रयं देवी तव रूपं सरस्वती। विभिन्नदर्शिनामाद्या ब्रह्मणो हि सनातनाः सोमसंस्थाः विहिसंस्था पाकसंस्था च सप्तयाः। तास्वदुच्चारणा देवी क्रियन्ते ब्रह्मवादिभिः अनिरिद्देश्यं तथा चान्या अर्धमात्रान्वितं परम्। अविकारक्षयदिवं परिणामविवर्जितं तवैतत्परमं रूपं यन्न शक्यं मयोदितुं। न चास्येन च तज्जिह्वा ताम्रोष्टादिभिरुच्यते इन्द्रोऽपि वसवो ब्रह्मा चन्द्रार्कौ ज्योतिरेव च। विश्वावासं विश्वरूपं विश्वेशं परमेश्वरं साङ्ख्या वेदान्तवादोक्तौ बहुशाखास्तिरीकृतौ अनादिमध्यनिधनं सदसन्न सदेव यत् एकत्वं नेकनाप्येकं भवभेदसमाश्रितम्। अनाख्यं षड्गुणाख्यं च वर्गाख्यं त्रिगुणाश्रेयं नानाशक्तिमतामेकं शक्तिवैभविकं परम्। सुखासुखं महासौख्यरूपं त्वयि विभाव्यते एवं देवि त्वया व्याप्तं सकलं निष्कलं च यत्। अद्वैतावस्थितं ब्रह्म यच्छद्वैते व्यवस्थितं येर्धानि चाये विनश्यन्ति चान्ये ये वा स्थूला ये च सूक्ष्माति सूक्ष्माः।
एवा भूमौ एतन्तरिक्षे न्यतो वा तेषां तेषां त्वत्त एवोपलब्धिः यच्चामूर्तौ यच्च मूर्तौ समस्तौ यद्वा भूतेष्वकमेकं च किञ्चित् यद्दिव्यस्तिक्ष्मातलेखेऽन्यतो वा त्वत्सम्बन्धं त्वत्स्वरैर्वञ्जनैश्च इति श्रीमार्कण्डेयपुराणे त्रयोविंशोऽध्याये अश्वतरप्रोक्तमहासरस्वतीस्तवं सम्पूर्णम्।